नमो नमः। अहम् एकं चिन्तनं प्रस्तौमि। कः सदा सहते व्यथां? कः सदा सहते व्यथां? इयं वचनं बृहत्कथामञ्जर्याम् अस्ति। एतत् सत्यं यत् कष्टं सोढुं कः न इच्छति। यदा कष्टं समागच्छति तदा मनः दुःखितं भवति। अरे कष्टमेव समागतम्, अहं किं करिष्यामि इति। कष्टस्य आगमनेन अस्माकं दुःखं परिवर्धते। कष्टं दूरे एव स्थातव्यं, समीपे न आगन्तव्यम् इति मनसि चिन्तनं वर्तते। कष्टात् वयं दूरे एव स्थास्यामः। कष्टमेव मानसं पीडयति। एवं चिन्तनं जनानां मनसु वर्तते। अतः कष्टात् दूरे स्थित्वा जीवनं यापनीयमिति जनानां मनसु क्रिया वर्तते, विचारः वर्तते। एतत् अपि अनुभूयते यत् दुःखं सुखं जीवनस्य आधारस्वरूपे स्तः। दुःखं समायाति, सुखं समायाति, दिवसः समायाति, रात्रिः समायाति। दिवसः यत्र तत्र रात्रिः। एवं न चिन्तनीयं यत् दुःखं जीवनस्य अङ्गस्वरूपं नास्ति। यत्र जीवनं तत्रैव सुखम् अस्ति, तत्रैव दुःखम् अस्ति। अन्ये सर्वे गुणाः एव एतदाश्रिताः सन्ति, ते अपि समागमिष्यन्ति। अतः अस्माभिः दुःखं न करणीयं। कष्टं समागमिष्यति, अस्माकं चेष्टया एव कष्टं दूरं भविष्यति। कष्टं दृष्ट्वा अस्माभिः ईदृशः व्यवहारः न करणीयः यत्र अस्माकं दुःखं पुनः पुनः वर्धिष्यते। अस्माभिः प्रयत्नः न करणीयः एवं न। यदा कष्टं समागच्छति तदा प्रयत्नः करणीयः, कथं कष्टं दूरं भविष्यति। योजना एव निर्मापयितव्या, योजनानुसारम् अस्माभिः कर्म करणीयं। कर्मणः करणेन एव अस्माकं कृते आनन्दः समागच्छति। अतः अस्माभिः आनन्देन एव स्थातव्यं, दुःखं विस्मृत्य सदैव सुखस्थितिः एव मनसु भवितव्या। यदि वयं सुखेन स्थास्यामः तदा अस्माकम् अवस्था दुःखमयं भवतु, दुःखमयी भवतु अथवा सुखमयी भवतु, तत्र हानिर्न भविष्यति। सुखात् अनन्तरं दुःखं, दुःखात् अनन्तरं सुखं, पर्यायेण सर्वं चलति। अतः दुःखं दृष्ट्वा अस्माभिः दुःखेन न दण्डह्यमानः भवितव्यम्। दुःखं समागच्छति, कष्टम् एव अनुभूयते। एतत् न एव कष्टस्य कारणात् वयं न जीविष्यामः। अङ्गस्वरूपम् अस्ति, दुःखम् अस्ति, सुखम् अस्ति, ते क्रमेण एव समागच्छतः। अतः तेषां क्रमेण वयं व्यथिताः न भविष्यामः। सर्वं सोढ्वा अस्माभिः कर्म करणीयं। दुःखं समायाति, जीवनम् अस्ति दुःखं। सुखं समायाति, सुखं जीवनम् अस्ति दुःखं। यथा मुद्रायाः एकस्मिन् पार्श्वे वर्तते, सुखमपि अन्यस्मिन् पार्श्वे वर्तते। दुःखं सुखम् एकस्याः मुद्रायाः पार्श्वद्वयमेव स्तः। एकस्मिन् पक्षे सुखम्, अन्यस्मिन् पक्षे दुःखम्। अतः सुखेन स्थातव्यं, दुःखं समागच्छति, दुःखेन अपि स्थातव्यम्।
दुःखं चिन्तयित्वा अस्माभिः दुःखस्य वर्धनं न करणीयं। दुःख एव स्थित्वा अस्माभिः कर्म करणीयं। यथा सीमान्तक्षेत्रे सैनिकाः कार्याणि कुर्वन्ति, भोजनं विस्मृत्य शयनं विस्मृत्य कर्मणि एव लग्नाः सन्ति। अन्या चिन्ता तेषां मनसि नास्ति। स्वकीयस्य जीवनस्य रक्षा एतत् एषा चिन्ता अस्ति। पुनश्च देशस्य रक्षा सर्वोपरि वर्तते, जीवनं समागच्छेत् चिन्ता नास्ति, परन्तु देशस्य रक्षा एव करणीया। एतादृशी भावना तेषां मनसि एव वर्तते। अतः ते दुःखं विस्मृत्य बहुगर्वेण सह आत्मसम्मानेन सह कार्याणि ते कुर्वन्ति, अत्र सन्देहः नास्ति। अतः अस्माभिः अपि एतादृशं कर्म करणीयं, दुःखं विस्मृत्य अस्माभिः धैर्यपूर्वकं सर्वं कार्यं करणीयमिति। नमो नमः, नमो नमः।